श्रीमद् वाल्मीकिरामायणम् अयोध्याकाण्डम् एकदशोत्तर शततमः सर्गः। पितुरपि मातुराचार्यस्य चाधिकपूज्यत्वं प्रतिपादयन् वसिष्ठ तदनुरोधिनाश्रितपरिपालनसिद्ध्यर्थं च भरतप्रार्थनां सफलयितुं राममचोदयत्। रामस्तु आचार्यात् पित्रोरेवाभ्यहितत्वं समर्थयन् तद्वचसश्च पूर्वमेवाङ्गीकृतवाचानदि क्रमणीयत्वं निरणयिषीत्। एवं विरुत्तरीकृतो भरतः प्रायोपवेशार्थं कुशासनं तस्तार। रामस्तस्य क्षात्रधर्मबहिष्कृतत्वं प्रत्यपादय तर्हि त्वदङ्गीकृतवनवासं प्रतिनिधिभूतोऽहं पूरय इति ब्रुवन्तं भरतम् असामर्थ्यमेव प्रतिनिधेर्विषय तदविषयो अहं निन्द्यः स्यामतो गच्छायोध्यां प्रतिज्ञापूर्तिसमनन्तरम् एव अहम् अयोध्यां प्रवेक्ष्य इति प्रतिज्ञाय पर्यसान्त्वयत्। वसिष्ठ ससदा रामं मुक्त्वा राजपुरोहितः अब्रवीद्धर्मसंयुक्त तं पुनरेवापरं वचः। पुरुषस्येह जातस्य भवन्ति गुरवः सदा, आचार्यश्चैव काकुत्स्थ पिता माता च राघव। पिता ह्येनं जनयति पुरुषं पुरुषशभ, प्रज्ञां ददाति वा चाचार्य तस्मात् स गुरुरुच्यते। सतेऽहं पितुराचार्यस्तव चैव परन्तप, मम त्वं वचनं कुर्वन्नतिवर्ते सतां गतिम्। इमाहिते परिषिदो ज्ञातयश्च नृपास्तथा, येषु तातनरं धर्म नातिवर्ते सतां गतिम्। बुद्धाया धर्मशीलाया मातुर्ना हि स्यवर्तितुम्, अस्या हि वचनं कुर्वन्नातिवर्ते सतां गतिम्। भरतस्य वचः कुर्वन् याचमानस्य राघव, आत्मानं नातिवर्तेस्त्वं सत्यधर्मपराक्रम। एवं मधुरयुक्तः स गुरुणा राघवः स्वयं प्रत्युवाच समासीनं वसिष्ठं पुरुषशभः। यन्माता पितरौ वृत्तं तनये कुरुतः सदा, न सुप्रतिकरं तत्तु मात्रा पित्रा च यत्कृतम्। यथाशक्ति प्रदानेन स्वापनोच्छादनेन च नित्यं च प्रियवादेन तश्वा संवर्धनेन च सहि राजा दशरथः पिता जनयिता मम, आज्ञापयन् मां यत्तस्य न तन्मिथ्या भविष्यति। एवमुक्तेन रामेण भरतः प्रत्यनन्तरम् उवाच विपुलो रस्कः सूतं परम दुर्मनाः, इह तु स्थण्डिले शीघ्रं कुशानस्थर सारथे आर्यं प्रत्युपवेक्ष्यामि यावन्मे संप्रसीदति। निराहारो निरालोको धनहीनो यथा द्विजः, शये पुरस्याज्जालायां यावन्मां प्रतियास्यति। स तु राममवेक्षन्तं सुमन्त्रं प्रेक्ष्य दुर्मनाः, कुशोत्तरमुपस्थाप्य भूमावेवास्थितः स्वयं। तमुवाच महातेजा रामो राजर्षि सत्तमः, किं मां भरत कुर्वाणं तात प्रत्युपवेक्ष्यसे। ब्राह्मणो ह्येकपार्श्वेन नरान् रोद्धुमिहार्हति, न तु मूर्धभिषक्
युक्तानाम् अविधिः प्रत्युपवेशने उत्तिष्ठ नरशार्दूलम् हित्वैतदा दारुणं व्रतम् पुरवर्यामितः क्षिप्रमयोध्याम्याहि राघव आसीनस्त्वेव भरतः पौरजानपदं जनम् उवाच सर्वतः प्रेक्ष्य किमार्यं नानुशासत ते दशोचुर् महात्मानं पौरजानपदाजनाः काकुस्तमभिजानीमः सम्यक् वदति राघवः एषोऽपि हि महाभागः पितुर्वचसि तिष्ठति अत एव न शक्ताः स्म व्यावर्तयितुम् मञ्चसा तेषामाज्ञाय वचनं रामो वचनमब्रवीत् एवं निबोधवचनं सुहृदां धर्मचक्षुषाम् एतच्चैवोभयं श्रुत्वा सम्यक् सम्पश्य राघव उत्तिष्ठ त्वं महाबाहो मां च स्पृश यतोदहम् अतोत्थाय जलं स्पृष्ट्वा भरतो वाक्यमब्रवीत् शृण्वन्तु मे परिषदो मन्त्रिणः शृणुयुस्तथा न चाये पितरं राज्यं नानुशासामि मातरम् एवं परमधर्मज्ञं नानुजानामि राघवं यदि त्ववश्यं वस्तव्यं कर्तव्यं च पितुर्वचः अहमेव निवस्यामि चतुर्दश वने समाः धर्मात्मा यस्य सत्येन भ्रातुर्वाक्येन विस्मितः उवाच रामः सम्प्रेक्ष्य पौरजानपदं जनं विक्रीतमाहितं क्रीतं यत्पित्रा जीविता मम न तल्लोपयितुं शक्यं मया वा भरतेन वा उपार्धिनी मया कार्यो वनवासे जुगुप्सितः युक्तमुक्तं च कैकेय्या पित्रा मे सुकृतं कृतं जानामि भरतं साक्षान्तं गुरुसत्कारकारिणं सर्वमेवात्र कल्याणं सत्यसन्धे महात्मनि अनेन धर्मशीलेन वनात् प्रत्यागतः पुनः भ्रात्रा सह भविष्यामि पृथिव्यापति उत्तमः वृतो राजा हि कैकेय्या मया तद्वचनं कृतम् अनृतान् मोचयानेन पितरं तं महीपतिम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे एकादशोत्तरतम शततमः सर्गः।